हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह तां मा आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाम् रथमध्यां हस्तिनात् प्रबोधिनीं श्रियं देविमुपहवये शीर्मा देवी जुषताम् कां सोस्मिताम् हिरण्यप्राकाराम् आर्द्राम् ज्वलन्ति तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णां तामिहोपहवये श्रियम् चन्द्राप्रभसाम् यशसा ज्वलन्तीम् श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनिमीं शरणम् प्रपद्ये अलक्ष्मी मे नश्चताम् त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपेतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं दधातु मे क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाद् निर्णुद्मे ऋणुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाम् करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकूतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम् श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आद्रां यः कर्णीं यष्टिं सुवर्णां हेम मालिनीम् सूर्यां हिरण्ययीं लक्ष्मी जातवेदो म आवह आद्राष्कर्णीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रा हिरण्मयीं लक्ष्मीं जातवेदोम आवह तां म आवह जातवेदो लक्ष्मीं जातवे मनपगामिनीम् जातवे यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहम् यः शुचि प्रयतो भूत्वा पञ्चदश च चञ्च श्रीकामः सततम् जपेत् पद्मानने पद्म उरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनम् मे लभतां देवि सर्वकामाश्च देहि पद्मानने पद्मवि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयि सन्निधत्स्व पुत्रं पौत्रं धनं धान्यं हस्तेष्वादि गवेरथं प्रजानां भवसि माता मातायुष्मतं तु करोतु मे धनमग्निर्धनं वायोर्धनं सूर्योर्धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनः न क्रोधो न च मात्सर्यं न ना लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलिये सरोजहस्ते धवलतारांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेत्रिभुवनभुतिकरिप्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वम् आविधात् शोभमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घम् आयुः इति श्रीसूक्तम्